नमो नमः महोदय। वक्रतुंड महाकाय सूर्यकोटि समप्रभा निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा। या कुन्देन्दुतुषारहारधारा या शुभ्रवस्त्रावृता या वीणावरदण्डमण्डितकरा या श्वेतपद्मासना या ब्रह्माच्युतशङ्करप्रभृतिभिर्देवैः सदा वन्दिता सा मां पातु सरस्वती भगवती निःशेषजाड्यापहा शुक्लां ब्रह्मविचारसार परमां आद्यां जगद्व्यापिनीं पीडापुस्तकधारिणीं अभयदां जाड्यान्धकारापहां हस्ते स्फाटिकमालिकां विदधतीं पद्मासने संस्थितां वन्दे तां परमेश्वरीं भगवतीं बुद्धिप्रदां शारदाम्। सरस्वती वंदनाम कुर्वन्तु। जय जय हे भगवती सुरभारती तव चरणों प्रणमामः। वागीश्वरी शरणं ते गच्छामः। जय जय हे भगवती सुरभारती तव चरणौ प्रणमामः। तमसि शरण्या त्रिभुवनधन्या सुरमुनिवन्दितचरणा रसमधुरा कविता मुखरा स्मितरुचिरुचिराभरणा। जय जय हे भगवती सुरभारती तव चरणौ प्रणमामः। अग्रे आसीना भवमानते कुन्दतुलिन शशि धवले हर जड़तां गुरु बुद्धिविकासां पंकज रुचि विमले ललित कलामयी ज्ञान पुस्तकारिणे मदिरासां नो तव पद कमले वैकुण्ठ विहारिणे। जय जय हे भगवती सुरभारती तव चरणौ जय जय भगवती सुरभारती तव चरणों प्रणमामः। नृङ्लकारः अद्य पठामः। हेतु हेतुमत् हेतु अर्थात महोदय, कारणं। श्रीमान महोदय, महोदय कल हम चले गए थे दूसरे क्लास में। कल हमारा कहीं और हमारा लिंक लग गया था। तो हेतु अर्थात कारणं, हेतुमत् अर्थात कार्यं। तो कारणं यदा भवति तदा एव कार्यं सम्भवति। तो यदि एकं कारणं पूर्वं वदामः तत्पश्चात् यदि किमपि कार्यं सम्भवति तो तादृशे वाक्ये लिङ्लकारः प्रयुज्यते। कार्यं कारणं च परस्मैपदिनः धातवः। धनी धनिनौ धनिनः, पदी पदिनौ पदिनः, परस्मैपदी धातुः, परस्मैपदिनः धातवः इति एतेषां सम्बन्धे लिङ्लकारः कथं रूपाणि चलन्ति लिङ्लकारस्य अत्र पश्यामः।
गम धातु लिंग लकार तो आगमिष्यत् अत्र आगमिष्यत् लिखितमस्ति। आगमिष्यत् इति शब्दस्य कः अर्थः? गमिष्यतु गमिष्यत् भवन्तु अगमिष्यतां भवन्तः अगमिष्यत्वम् अगमिष्यत् भूतकाले यदि काचित् वार्ता अस्ति भूतकालान्तर्गतं भविष्यम् अपि सूचयति तादृशं वाक्यस्य उदाहरणं यदि वृष्टिः अभविष्यत् तर्हि शस्यं सम्यक् अभविष्यत्। यदि वर्षा हुई होती तो फसल भी अच्छी हुई होती। दोनों वाक्य भूतकाल के अंदर हैं। एक कार्य का आधार अर्थात कारण बन रहा है, वर्षा का होना कारण है और अच्छी फसल का होना कार्य। तो एकम कारणम पूर्वम वाक्येन वदामः पुनश्च कार्यस्य अपि संभवति। तो एकस्मिन्नेव वाक्ये भावद्वयं कथम आगच्छति? लिङ्लकारेण। लिङ्लकार रचनायाम् अपि पश्यतु। लङ्लकार भूतकालस्य सूचकः अस्ति और लिट् लकारः भविष्यकालस्य सूचकः अस्ति। तो भविष्यकालस्य लृ अत्र दृश्यते और लङ्लकारस्य न अत्र दृश्यते। अर्थात अक्षर द्वयम् अत्र यदि पश्यामः अक्षरत्रयं तो किं भवति? द्वयोः मेलनम् अत्र अस्ति। अर्थात भविष्यकालस्य भूतकालस्य द्वयोः एकत्र मेलनं लिङ्लकारे भवति। पुनश्च एकः कारण एकः हेतुः भवति। एक द्वितीयं हेतुमत् भवति, कार्यं भवति, हेतुमान् भवति अथवा हेतुमत् भवति। तो एकं कार्यं कार्यं सर्वप्रथमं कार्यं यदि छात्रः परिश्रमम् अकरिष्यत् तर्हि श्रेष्ठ अंकैः उत्तीर्णः अभविष्यत्। यदि छात्र ने परिश्रम किया होता तो अच्छे अंकों से उत्तीर्ण हो गया होता। इस प्रकार के वाक्यों की रचना लिङ्लकारस्य सहयोगेन कुर्मः। अर्थात कार्यम अपि लिङ्लकारे कारणम अपि लिङ्लकारे द्वयोः रूपं लिङ्लकारे चालयामः। यदि भवान् अयोध्यायां पूर्वम् आगमिष्यत् तर्हि अधुना तस्य स्मृतिः अभविष्यत्। तस्य स्मृतिः अभविष्यत्। इतः पूर्वं ये अयोध्यां गतवन्तः ये आगमिष्यन् अयोध्यां तेषां मनसि तेषां चित्रम् अभविष्यत्। तेषां दृश्याणां चित्रम् अभविष्यत्। तो भवन्तः आगमिष्यन् इत्यादि अस्ति। तो रूपं पूर्वं स्मरामः, पश्चात् वाक्यरचनां कुर्मः। अवदत् अवदत् अहं वदामि महोदय। भवान् आगमिष्यत् भवन्तौ आगमिष्यताम्
भवन्तः अगमिष्यन् त्वम् अगमिष्यः युवाम् अगमिष्यतम् यूयम् अगमिष्यत अहम यहाँ पर तो नहीं लिखा है हम अगमिष्यः आवाम अगमिष्यताम् वयम् अगमिष्यत यत्र न लिखितमस्ति तत्र चिन्तयतु। अहम अगमिष्यम् आवाम अगमिष्याव वयम् अगमिष्याम। अन्यजना वदतु। महोदय भवान् अगमिष्यत् भवन्तो अगमिष्यात् तम् भवन्तः अगमिष्यन् त्वाम् अगमिष्यः युवाम् अगमिष्यतम् यूयम् अगमिष्यतः अहम् अगमिष्यम् आवाम् अगमिष्याम् वयम् अगमिष्याम। तो सुवर्णा वदति। नमो नमः महोदय। नमो नमः वदतु। भवान् अगमिष्यत् भवन्तो अगमिष्यताम् भवन्तः अगमिष्यत् भवन्तः अगमिष्यन् त्वम् अगमिष्यः युवाम् अगमिष्यतम् यूयम् अगमिष्यत अहम् अगमिष्यम् आवाम् अगमिष्यामि वयम् अगमिष्यामः। धन्यवाद। वद धातु अन्यजना वदतु। महोदय भवती अवदिष्यत् भवत्यौ अवदिष्यताम् भवत्यः अवदिष्यन् त्वम् अवदिष्यः युवाम् अवदिष्यताम् यूयम् अवदिष्यत् अहम् अवदिष्यम् आवाम् अवदिष्याव वयम् अवदिष्याम। भवती अवदिष्यत् भवत्यौ अवदिष्यताम् भवत्यः अवदिष्यन्। तो अहम् अवदिष्यम् आवाम् अवदिष्यामः। यदि भवती अवदिष्यत् तर्हि आशुतोषः अगमिष्यत्। यदि आपने कह दिया होता तो आशुतोष आ गया होता। यदि भवती आशुतोषम अवदिष्यत् तर्हि आशुतोषः निश्चयेन अगमिष्यत्। यदि आपने आशुतोष से कहा होता तो फिर वह तो आ ही गया होता। ये सारी बातें भूतकाल की। भूतकाल के अंदर भी एक पहले जो कार्य हुआ वह भूतकाल का हो गया और उसी में जो बाद का हुआ वो भविष्य हो गया। तो भूत के अंदर भी दो तरह के समयों की कल्पना, भूत और भविष्य दोनों की एक साथ कल्पना लिंगलकार में, संपूर्ण मिलाकर के भूतकाल। परंतु संपूर्ण भूतकाल के अंदर भी एक इस तरह भूतकालस्य आधारः भवति पुनः भूतकाले एव भविष्यस्य कल्पना कार्य रूप, अर्थात केवलम कल्पना एव वस्तुतः कार्यं तो न अभवत्। यदि भगवान श्री रामचंद्रः स्वर्णमृगं न अनु अगमिष्यत् अन्वगमिष्यत् तर्हि सीताहरणं न अभविष्यत्। यदि भगवान श्री रामचंद्र स्वर्णमृगं अनुगमनं न अकरिष्यत् तर्हि
सीतायाः हरणं न अभविष्यत्। यदि कैकेयी वरद्वयं न अयाचिष्यत् तर्हि रावणस्य वधः न भविष्यत्। एवं चिन्तयतु, भूतकाले अपि एकं कार्यं एकं कारणं पूर्वं तु कारणं तु तादृशी वाक्यरचना यदा कुर्मः तादृशे वाक्ये लिङ्लकारस्य उपयोगः। भू धातुः अभविष्यत्। पठतु, कः पठिष्यति जन। पठतु। अन्य लोग भी पढ़े जो पढ़ चुके हैं, उसके अतिरिक्त जो बचे हैं। श्याम सुंदर जी पढ़ेंगे, पढ़े सुंदर श्याम। आम महोदय। हाँ, बदल। भवान् अभविष्यत्, भवन्तौ अभविष्यताम्, भवन्तः अभविष्यत्, त्वम् अभविष्यः, युवाम् अभविष्यतम्, यूयम् अभविष्यत, अहम् अभविष्यम्, आवाम् अभविष्याव, वयम् अभविष्याम। पुनः अन्य जना पठतु। उर्मिला यादव अस्ति। आम महोदय। उर्मिला अस्ति। जो लोग नहीं बोल पाए हैं वो लोग बोले। बारी बारी से महोदय भूत बताना है। लिंग लकार भूतकाल। लंग लकार भूतकाल। अत्र लिंग लकार भूत भविष्य द्वयस्य बोधः। सम्मिलितम्। हाँ। अन्य जना जो लोग नहीं बोल पाए हैं वो बोले। सब लोग अभ्यास करें। एक मल्ल जना पहलवान क्या करता है, अपने दंड बैठक अभ्यास करता है। अपने करेगा तो उसको लाभ होगा, दूसरे का सुनेंगे केवल कथा सुनेंगे। ललिता बोले, मिलिंद कौलापुरे बोले। भवान् अभविष्यत्, भविष्यत्, भवन्तौ अभविष्यताम्, भवन्तः अभविष्यन्, त्वम् अभविष्यः, युवाम् अभविष्यतम्, यूयम् अभविष्यत्, अहम् भविष्यामि, आवाम् अभविष्यामः, वयम् अभविष्यामः। हाँ, उत्तम। तो भवान् यदि भवान् चिकित्सकः भविष्यत् तर्हि जनानां सेवाम् अकरिष्यत्, रुग्णानां सेवाम् अकरिष्यत्। यदि भवान् सैनिकः भविष्यत् तर्हि देशसंरक्षणम् अकरिष्यत्। चलतु, ललिता पठतु। ललिता अस्ति, ललिता मिश्रा। नमो नमः महोदय। अभविष्यत्, भविष्यताम्, भवन्तः अभविष्यन्, त्वम् अभविष्यः, युवाम् अभविष्यतम्, यूयम् अभविष्यत्, अहम् अभविष्यम्, आवाम् अभविष्याव, वयम् अभविष्यामः। और लोग जो नहीं बोल पाए हैं बारी बारी से आवे सामने। हम बदाम महोदय। जितेंद्र जी तो बोल ही लेते हैं, और लोग भी बोले। जो लोग छिपे रहते हैं सोचते हैं कि गलत कहीं ना हो जाए। गलत होने दीजिए। हम बदाम महोदय। हम पठान महोदय। हाँ, बदत। भवान् अहसिष्यत्, भवन्तौ अहसिष्यताम्, भवन्तः अहसिष्यन्, त्वम् अहसिष्यः, युवाम्
अहसिष्यतम् यूयम् अहसिष्यत अहम् अहसिष्यम् आवाम् अहसिष्याव वयम् अहसिष्याम। अन्य जना पठतु, दूसरे लोग पढ़ें। अहं वदामि। वदतु। भवान् अशिष्यत भवन्तो अशिष्यताम् भवन्तः अशिष्यन् त्वम् अशिष्यः युवाम् अशिष्यतम् यूयम् अशिष्यत अहम् अशिष्यम् आवाम् अशिष्याव वयम् अशिष्याम। वाक्यं वदतु। भवान् अहसिष्यत्। यदि भवान् न अहसिष्यत्, यदि भवान् न अपतिष्यत् तर्हि यदि द्रौपदी न अहसिष्यत् तर्हि महाभारतं न अभविष्यत्। या तो कारणम एकम कारणम यदि शूर्पणखा न उपहासम शूर्पणखा यदि शूर्पणखा न आगमिष्यत् तर्हि रावणस्य वधः न अभविष्यत्। यदि शूर्पणखा न आगमिष्यत् तर्हि रावणस्य वधः अपि न अभविष्यत्। यदि वने रामस्य पार्श्वे शूर्पणखा न आगमिष्यत् तर्हि रावणस्य वधः अपि न अभविष्यत्। एकं कारणम् एकं कार्यं। महोदय, अगर नरेंद्र मोदी न आगमिष्यत् तर्हि श्री राम प्राण प्रतिष्ठा न आगमिष्यत् अभविष्यत् जी। तो एतादृश कार्यं भूतकालिक कार्यविषये वदामः। यदि कृष्णः अष्टम पुत्रः न अभविष्यत् तर्हि कंसः वधः न अभविष्यत्। कंसस्य वधः न अभविष्यत्। यदि यूयं न अहसिष्यत् तर्हि सः न अपतिष्यत्। यदि तुम लोग हंसे नहीं होते तो वह गिरा भी नहीं होता, अथवा यदि वह गिरा नहीं होता तो तुम लोग हंसे नहीं होते। यदि सः न अपतिष्यत् तर्हि यूयं न अहसिष्यत्। अहं वदामि महोदय वाक्यम्। यदि भवान् न अपाठयिष्यत् तर्हि वयं न अपठयिष्याम। एवं वाक्य प्रयोगं कुर्मः भूतकाले। अब
अपि भविष्यस्य कल्पना। पठ धातुः अपठिष्यत् अपठिष्यताम् अपठिष्यन् अपठतु का पठिष्यते महोदय वदतु। भवान् अपठिष्यत् भवन्तः अपठिष्यताम् भवन्तः अपठिष्यन् त्वम् अपठिष्वः युवाम् अपठिष्यतम् यूयम् अपठिष्यत अहम् अपठिष्यम् आवाम् अपठिष्याव वयम् अपठिष्यामः। वाक्यं वदतु। अपठिष्यत् यदि छात्रः परिश्रमेण अपठिष्यत् तर्हि निश्चयेन उत्तीर्णः अभविष्यत्। एतादृशवाक्यं वदतु। यदि गुरुदेवः पूर्वः अपठिष्यत् अहम् अपठिष्यतः अहम् अपठिष्यामि। अपठिष्यामि जी महोदय। यदि आचार्यः अपाठिष्यत् यदि तर्हि अहं निश्चयेन अपठिष्यामि। जी महोदय। महोदय वाक्यं वदामि। वदतु। यदि विद्युतं न आगमिष्यत् तर्हि वयं न अपठिष्यामः। तर्हि वयं न अपठिष्यामः। तो अग्रे रक्ष पतधातु किमस्ति पठति रक्ष रक्ष धातु पठतु। किं लिखितमस्ति सुवर्णा वदतु। हाँ वदति। भवति अरक्षि भवति अरक्षत् भवति अरक्षित रक्षिष्यत् भवति अरक्षिष्यत् भवत्यो अरक्षिष्यताम् भवत्याः अरक्षिष्यन् त्वम् अरक्षिष्यः युवाम् अरक्षिष्यतम् यूयम् अरक्षिष्यत अहम् अरक्षिष्यामि आवाम् अरक्षिष्यामः वयम् अरक्षिष्यामः। भवति अरक्षिष्यत्। यदि आप भवति रक्षा किया होता तो बालकः सुरक्षितः अभविष्यत्। यदि भवती अरक्षिष्यत् तर्हि बालकः सुरक्षितः अभविष्यत्। यदि सैनिकः यदि भवान् गीताम् अपठिष्यत् तर्हि भवान् उत्तमम् उपदेशाः मिलिष्यत् न अमिलिष्यत् अमेलिष्यत्। तत्र मिल धातु लिख धातु किं भवति लेखिष्यति मेलिष्यति एवं रूपं चलति तादृशम्।
लिख धातु अत्र लिखिष्यति नास्ति पश्यतु यथा मया उक्तं लेखिष्यति यदि भवान् पत्रम् अलेखिष्यत् तर्हि कार्यं तु निश्चयेन अभविष्यत्। यदि आपने पत्र लिख दिया होता तो काम हो गया होता। यदि मंत्री महोदयः पत्रम् अलेखिष्यत् तर्हि अस्माकं कार्यं तु सौविध्येन अभविष्यत्। यदि भारतीय सेना अरक्षिष्यन् तर्हि भारतीय जनाः सुरक्षिताः अभविष्यन्। भविष्य का टाइप होगा गायब होगा। अस्तु महोदय सम्यक् अस्ति। सर्वत्र ध्यानं देय। कुत्र बहुवचनम् अस्ति बहुवचन अस्य प्रयोगम् पुरुषः भविष्यन् पुरुषः वचनं द्वयं संगत रूपेण योजनं कुर्मः। उपयुक्त योजनं यदा कुर्मः तदा वाक्यं शुद्धम्। भवान् यदि पत्रम् अलेखिष्यत् तर्हि कार्यं निश्चयेन अभविष्यत्। भवन्तः यदि पत्राणि अलेखिष्यन् तर्हि निश्चयेन अस्माकम् उपकारः अभविष्यत्। यदि भवान् कविताम् अलेखिष्यत् तदा सम्यक् अभविष्यत्। सुन्दर। यदि तर्हि अपि आगच्छति। कारणम् एकं कारणम् अस्ति एकं कार्यम्। नृङ्लकारः अत्र भूत भविष्य द्वयोः एकत्र दर्शनम्। धातु वयं परीक्षा लेखिष्याम तर्हि यदि वयं परीक्षा पत्रम् अलेखिष्याम तर्हि वयम् उत्तीर्ण अलेखिष्याम। अस्तु महोदय। उत्तीर्णाः भूधातु संगे किं भवति अभविष्याम। प्रथमा विभक्ति बहुवचन वयं बहुवचन तथा प्रथमा विभक्ति बहुवचन उत्तीर्णाः अभविष्यामः। यदि वयं परीक्षायाम् उत्तमम् अलेखिष्यामः तर्हि निश्चयेन उत्तमान् अंकान् प्राप्तवती। अस्तु महोदय। भवति एकस्मिन्नेव लकारे लृङ्लकारे एव कार्यमपि कारणमपि। हाँ महोदय बस आ जाएंगे धीरे धीरे अनुवाद बनाने। धातु सर्वेषां पार्श्वे सर्वः गुणः न भवति। प्रकृति प्रदत्ताः गुणाः अपि भवन्ति परन्तु परिश्रमः अस्माकं हस्ते अस्ति। परिश्रमेण अभ्यासेन विद्या वर्धते। धातु पठतु का पठते। आम महोदय। चंपालाल जंगीद ये तो कभी बोले जो लोग नहीं बोलते हैं वो लोग बोले। केवल आएंगे दर्शन करके बच जाएंगे तो आधा अधूरा। उनको जब तक बोलेंगे नहीं तो बोलने में प्रवीण नहीं होंगे। और कोई बोला जो नहीं बोला है महोदय न वदामि। भक्ति अकरिष्यत् भक्तियो अकरिष्यताम् भक्त्या अकरिष्यन् त्वम् अकरिष्यः युवाम् अकरिष्यतम् यूयम् अकरिष्यत् अहम् अकरिष्यम्
आवाम अकरिष्याम वयम अकरिष्याम। महोदय क्रिया धातु मतलब करने के योग में आएगा ना? चिंतनम करोति अचिंतयिष्यत् सोचना। भवान यदि कल्पवृक्षस्य अधः अचिन्तयिष्यत् तर्हि कार्यं पूर्णम् अभविष्यत्। भवान कल्पवृक्षस्य अधः, अधः योगे षष्ठी, कल्पवृक्षस्य अधः यदि अचिन्तयिष्यत्, यदि कल्पवृक्ष के नीचे बैठकर सोचा होता आपने तो फिर आपका काम पूरा हो गया होता। यदि भवान कल्पवृक्षस्य अधः अचिन्तयिष्यत् तर्हि भवतः कार्यं पूर्णम् अभविष्यत्। त्वम् अचिन्तयिष्यः युवाम् अचिन्तयिष्यताम् इत्यादि पठतु का पठतु। वो लोग नहीं बोल पाए, वो देख के पढ़े। अहं न वदामि महोदय। वदतु। भवान् अचिन्तयिष्यत्, भवन्तौ अचिन्तयिष्यताम्, भवन्तः अचिन्तयिष्यन्, त्वम् अचिन्तयिष्यः, युवाम् अचिन्तयिष्यतम्, यूयम् अचिन्तयिष्यत्, अहम् अचिन्तयिष्यम्, आवाम् अचिन्तयिष्याव, वयम् अचिन्तयिष्याम। तो अहम अचिन्तयिष्यम्, यदि अहम सम्यक रूपेण अचिन्तयिष्यम्, यदि अच्छी तरह से भली भांति मैं सोचा होता तो क्या होता। तुम इस तरह का वाक्य बना। यदि अहम सम्यक रूपेण अचिन्तयिष्यम् तर्हि निश्चयेन साफल्यम् अप्राप्स्यम्। यदि अस्माकं संकल्पः सुदृढः भवति तर्हि कार्यमपि पूर्णः भवति। तो तादृश संदर्भे यदि अहं सम्यक् रूपेण अचिन्तयिष्यम् तर्हि अस्माकं कार्यं, तर्हि मम कार्यमपि पूर्णम् अभविष्यत्। तो कार्यं प्रथम पुरुषे अस्ति अतः अभविष्यत्, अहम् उत्तम पुरुषे अस्ति अतः अचिन्तयिष्यम्। पठतु अग्रे चलामः। पठतु पठधातु। यदि सः अचिन्तयिष्यत् तदा सम्यक् अभविष्यत्। यदि सः सम्यक् अचिन्तयिष्यत् तर्हि कार्यमपि सम्यक् अभविष्यत्। वदतु पठतु सुंदर श्याम। भवान् अकथिष्यत, भवन्तौ अकथिष्यताम्, भवन्तः अकथिष्यन्, त्वम् अकथिष्यः, युवाम् अकथिष्यतम्, यूयम् अकथिष्यत, अहम् अकथिष्यम, आवाम् अकथिष्याव, वयम् अकथिष्याम। दा धातु दान अर्थे भवति अदास्यत्। पठतु। अहं पठामि महोदय। भवती अदास्यत्, भवत्यौ अदास्यताम्, भवत्यः अदास्यन्, त्वम् अदास्यः, युवाम् अदास्यतम्, यूयम् अदास्यत, अहम् अदास्यम, आवाम् अदास्याव, वयम् अदास्याम। धन्यवाद महोदय। यदि भवती दानम् अदास्यत तर्हि भिक्षुकः प्रसन्नः अभविष्यत्। यदि कर्णः कवचकुण्डलं दानम् अदास्यत
तर्हि निश्चयेन पाण्डवस्य विजयः अभविष्यत्। यदि यदि कर्णः भग दानं न अदास्यत पाण्डवस्य जयः न भविष्यत्। यदि श्रीकृष्णः अर्जुनाय यदि भगवान उपदेशं न अदास्यत तर्हि अर्जुनः विजयी न अभविष्यत्। यदि भगवान धनम अदास्यत तदा अहम दानम अदास्यम्। यदि भवान् ज्ञानं अदास्यत् तर्हि वयं विद्वान् अभविष्यत्। अभविष्यम् अहं यदि कलिजुगः कल्पवृक्षः अभविष्यत् कलिजुगः कल्पवृक्षः तेषां कृते अस्ति कलियुगः कलिजुगस्य नियमानां पालनं ये कुर्वन्ति। कलिजुगस्य अस्तु महोदय। नियमः कलियुगः त्रेतायुगस्य नियमः सतयुगस्य कृतयुगस्य नियमः भिन्नः भिन्नः। अतः कलिजुगस्य नियमाः ये सन्ति तान् ये परिपालयन्ति ते एव धनिकाः ते एव बहुवेगेन धनिकाः भविष्यन्ति। राजा कलि अतः तादृशम् आचरणीयम्। परन्तु अन्ते कुत्र गमिष्यति एतस्य ज्ञानं न भवति। अन्ते सर्वदा आत्मरूपेण सत्यं निवसति। सत्यस्यैव सदा कस्मिंश्चिदेव जुगे सत्यस्य विजयः धर्मस्य विजयः सदा भवति। माया रूपेण आगत्य प्रलोभन रूपेण आगत्य कलिजुगः बुद्धिं भ्रामयत्। परन्तु तात्कालिक लाभाय कलियुगीन नियमः उत्तमं प्रतिभाति अस्ति एव न तादृशम्। तस्य अन्तः सुखदः न भवति। भवति अदास्यत भवति यदि दानम् अदास्यत तर्हि सः प्रसन्नः अभविष्यत्। भवत्येव अदास्यताम् द्विवचन। यदि आप दोनों महिलाओं ने दे दिया होता, यदि भवत्यो वस्त्राणि अदास्यताम् तर्हि भिक्षुकी प्रसन्ना अभविष्यत्। यदि भवत्यः अन्नानि भिक्षुकेभ्यः अन्नानि अदास्यन् तर्हि भिक्षुकाः प्रसन्नाः अभविष्यन्। तो वाक्यं रचनीयम्, वाक्यं वक्तव्यम्। और स्वमनसापि एकं वाक्यं वदतु। यदि भवान् ज्ञानम् अदास्यत् तर्हि वयं विद्याम् अदास्यामः। यदि चंपालाल अभविष्यत् तर्हि पूर्वमेव अवदिष्यत्। रोहित पांडे पश्चात वदति। तो भूतकालस्य वार्ता विषये वदामः।
या धातु अयाश्यत अयाश्यताम अयाश्यन यदि भवान अयाश्यत भवन्तौ अयाश्यताम भवन्तौ अयाश्यन् पठतु अपठतु महोदय वदतु भवान् अज्ञास्यत् भवन्तौ अज्ञास्यताम् भवन्तः अज्ञास्यन् त्वम् अज्ञास्यः युवाम् अज्ञास्यतम् यूयम् अज्ञास्यत् अहम् अज्ञास्यम् आवाम् अज्ञास्याव वयम् अज्ञास्याम। क्री धातु खरीदना वि उपसर्गम योजयामः विक्री क्री क्रयणम विक्री विक्रयणम यदि भवान कार्ययानम अक्रेष्यत यदि वयं समयदानम अदास्यामः तर्हि वयं क्रियानम अप्राप्स्यामः उत्तमम्। तो भवान अक्रेष्यत यदि भवान कार्ययानम अक्रेष्यत तर्हि सौविध्यम अभविष्यत सुविधाजनकम यात्रा सौविध्यपूर्णा अभविष्यत यदि भवान कार्ययानम अक्रेष्यत यदि आपने कार खरीद लिया होता तो फिर यात्रा आराम की हुई होती। यदि भवान कार्ययानम अक्रेष्यत तर्हि भवतः यात्रा सौविध्यपूर्णा अभविष्यत। अक्रेष्यः अक्रेष्यतम् अक्रेष्यति इत्यादि पठतु एकवारम्। आं महोदय पठामि। वदतु। भवान् अक्रेष्यत् भवन्तौ अक्रेष्यताम् भवन्तः अक्रेष्यन् त्वम् अक्रेष्य युवाम् अक्रेष्यतम् यूयम् अक्रेष्यत अहम् अक्रेष्यम् आवाम् अक्रेष्याव वयम् अक्रेष्यामः। धन्यवादः। भी धातु डरना विभेति अत्र यदि पूर्वं योजयामः तर्हि रूपम् अभेष्यत् भी धातु भी लिट् लकारस्य स्य आगच्छति पठिष्यति तो स्य भवति भी धातु भी ई स्थाने ए भवति यथा लिख धातु ई अस्ति तो लेख भवति अलेखिष्यत् तर्हि अभेष्यत् तो भवान अभेष्यत् भवन्तौ अभेष्यताम् भवन्तः अभेष्यन्। महोदय भी भय के अर्थ में आएगा क्या? हाँ विभेति भी धातु का ही अर्थ विभेति चलता है। विभेति विभीता बिभ्यति जनाः बिभ्यति जनाः दुर्जनेभ्यः बिभ्यति जनाः व्याघ्रात् बिभ्यति यदि भवान तदा न अभेष्यत तर्हि भवान विजयम् अप्राप्स्यत। यदि समय करो तो सकते हो। करो तो
लिंग लकार अभेष्यत। यदि भवान न अभेष्यत चला तो पठतो। आं महोदय पठामि। आम् भवान् अभेष्यत् भवन्तौ अभेष्यताम् भवन्तः अभेष्यन् त्वम् अभेष्यत् युवाम् अभेष्यतम् यूयम् अभेष्यत अहम् अभेष्याम् आवाम् अभेष्याव वयम् अभेष्यामः। अहम् अभेष्यम् यदि अहम् तदा यदि अहम् अभेष्यम् तर्हि अहम् कार्यं न अकरिष्यम्। यदि अहम् तदा अभेष्यम् तर्हि कार्यमेव पूर्णं न अकरिष्यम्। रुद् धातु रूपं कथं भवति? अ आरम्भे आगच्छति। रुद् धातु रोदिति लट्लकारे भवति रोदिति। अत्र रोदिष्यति यदि लिट्लकारे भविष्यकाले भवति, परन्तु लङ्लकारे अ आगच्छति आरम्भे, तो द्वयोः मेलनम् अरोदिष्यत्। यदि आप रोए होते, यदि आप अयोध्या में उस समय रहे होते राम के समय में, तो जरूर आप रो दिए होते। यदि भवान राम वन गमन काले अयोध्यायाम अभविष्यत् तर्हि निश्चयेन अरोदिष्यत्। वियोग कारणात् अरोदिष्यत्। त्वम् अरोदिष्यः इत्यादि अस्ति। पठतु पठतु वदतु। आं महोदय। सुवर्णा बोलो। हाँ महोदय। भवान् अरोदिष्यत् भवन्तौ अरोदिष्यताम् भवन्तः अरोदिष्यन् त्वम् अरोदिष्यः युवाम् अरोदिष्यतम् यूयम् अरोदिष्यत् अहम् अरोदिष्यम् आवाम् अरोदिष्याव वयम् अरोदिष्याम। धन्यवाद। अनंत शब्द चतुर्थी देवता तो रोहित। चतुर्थी रूपम मनः मनसि मनांत मनः मनसि मनांत मनसा मनोभ्याम मनोभिः मनसे मनोभ्याम मनोभ्यः मनसः मनोभ्याम मनोभ्यः मनसः मनसो मनसाम मनसि मनसो मनस ये मनः ये मनसि ये मनांसि। नमो नमः।
अस्माकं मनस्सु रामः श्रीरामः भवेत्। अस्माकं मनस्सु श्रीरामः भवेत्। अस्माकं मनोभ्यः श्रीराम विग्रहः रोचते। अस्माकं मनोभ्यः श्रीराम विग्रहः रोचते। अस्माकं मनोभ्यः श्रीरामस्य बाल विग्रहः बहु रोचते। एवं वाक्यं वदतु। विग्रह किं भवति महोदय? विग्रह अर्थात श्रीराम विग्रह अयोध्यायां प्रतिष्ठापनं भवति। विग्रहे प्राण प्रतिष्ठा। विग्रह अर्थात आम्। मूर्तिः। शरीरम विग्रह अर्थात शरीरम। अस्तु महोदय। श्रीरामस्य विग्रहः कृष्ण प्रस्तरैः निर्मितम् अस्ति। कृष्ण प्रस्तरैः कृष्ण शिलाखण्डैः तत्र कृष्ण प्रस्तरैः निर्मितः श्रीरामस्य विग्रहः बहु मनोहारी प्रतिभाति। अस्माकं मनोभ्यः बहु रोचते, अतीव रोचते। मनसः मनोभ्यः पंचमी। मनसः श्रीरामस्य निष्कासनं कश्चिदपि कर्तुं न शक्नोति। यथा सूरदासः श्रीकृष्णं प्रति वदति कि मम मनसः तु भवान् कदापि गन्तुं न शक्नोति। भक्त सूरदासः श्रीकृष्णं वदति, हे भगवान्, मम मनसः कदापि बहिर्गन्तुं न शक्नोति। अस्माकं मनसि एव सर्वदा भविष्यति। मनः मनसि मनांसि रूपाणि चलन्ति। एवं नास्ति बालकः बालकौ बालकः। तो मनः शब्द नपुंसक लिंगे अस्ति। पयः शब्द नपुंसक लिंगे अस्ति। पठतु। पय अर्थात जलम, पय अर्थात दुग्धम। पयसा कमलम कमलेन पयः, पयसा कमलेन विभाति सरः। पैसा का अर्थ क्या है? वहां सरोवरे जलम, जल के द्वारा कमल की शोभा होती और कमल के द्वारा तालाब की शोभा होती। पयसा कमलम कमलेन पयः, पयसा कमलेन विभाति सरः। शशिना च नभः, नभसा च शशिः, शशिना नभसा किमस्ति? शशिना चंद्रमा के द्वारा, नक्षत्राणि। महोदय, प्रथमा और द्वितीय में एक वचन, द्विवचन और बहुवचन तीनों एक ही प्रकार से है। नपुंसक लिंगे नियमः अस्ति प्रथमा द्वितीया एक समान। अच्छा जी। फलं फले फलानि, फलं फले फलानि द्विवारं। पुस्तकं पुस्तके पुस्तकानि, जी। पुस्तकं पुस्तके पुस्तकानि। प्रथमा द्वितीया एक समान रूपम। वारि वारिणी वारिणी, वारि जी। वारिणी वारिणी। पयः पयसि पयांस, पयः पयसि पयांस। वस्तु वस्तुनि वस्तूनि, वस्तु वस्तुनि वस्तूनि। जी। तृतीयातः पुल्लिंगवत्। केवल प्रथमा यदि स्मरणे अस्ति तो द्वितीया स्वयं आगच्छति, तृतीयातः पुल्लिंगवत् रूपं चालयामि। पठतु। सुवर्णा काम्यहम् अग्रे। पयः
बदल पया पयसी पयांसी पयः पयसी पयांसी पयसा पयोभ्याम पयोभिः पयसे पयोभ्याम पयोभ्यः पयसः पयोभ्याम पयोभ्यः पयसः पयसोः पयसाम पयसी पयसोः पयसु हे पयः हे पयः हे पयसी हे पयांसी। धन्यवाद। अन्यजन वदतु जगत् शब्द तपस्लिङ्गस्तु पठामि अहं वदतु वदतु शीघ्रं शीघ्रं वक्तव्यं जगति जगत जगति जगन्ति जगत जगति जगन्ति जगते जगता जगद्भ्याम जगद्भिः जगद्भ्यः जगते जगद्भ्याम जगद्भ्यः तो जगत्सु हे जगते जगतः जगद्भ्याम जगद्भ्यः जगतः जगतो जगताम् जगति जगतोः जगत्सु हे जगत हे जगति हे जगन्ति। हे जगत हे संसार जगत भी संसारों के द्वारा जगते संसार के लिए महापुरुषा है जगत जगते बहु किमपि कार्यं कुर्वन्ति मिलिंद वदतु धनुः धनुषि धनुषि धनुः धनुषि धनुषि धनुषा धनुर्भ्यां धनुर्भिः धनुष्ये धनुर्भ्यां धनुर्भ्यः धनुषः धनुर्भ्यां धनुर्भ्यः धनुषः धनुषो धनुषां धनुषि धनुयोः धनुषोः धनुषु हे धनुः हे धनुषा यानी धनुष से बहुत से बाण निकलते हैं तो धनुषा बहु बाणाः निस्सरन्ति धनुषा शराः निस्सरन्ति शरांसि निस्सरन्ति धनुषः ईशवः निस्सरन्ति बाणाः निस्सरन्ति धनुर्भ्यः बाणाः निस्सरन्ति पंचमी धनुषः हाँ महोदय मगन मिश्र जी बोलेंगे बोले हविष शब्द तथा हवि हवि हविषि हवेंसी हवि हविषि हवेंसी हवि हवन कर हवन के साथ हविषा हाँ महोदय हम वदामि वेद मंत्रे अस्ति न देवाय हविषा विधेम हिरण्यगर्भः समवर्तताग्रे तथाग्रे भूतस्य जातः पतिरेक आसीत् स दादाधार पृथ्वीं व्यामुते मां कस्मै देवाय हविषा विधेम। हविः अर्थ महोदय हविष के द्वारा हवन के द्वारा हविः को साकल्य हम प्रसन्न करें हम वदामि महोदय हविः हविषि हविंसि हविः हविषि हविंसि हविषा हविर्भ्यां हविर्भिः हविषे हविर्भ्यां हविर्भ्यः हविषः हविर्भ्यां हविर्भ्यः हविषः हविषो हविषाम् हविषि हविषो हविषु हे हवि हे हविषि हे हविंसि। अधो निर्दिष्ट वाक्यानि अवधानपूर्वकं सावधानतया पठत काव्यं यशसे भवति अर्थात यश प्राप्ति के लिए होता है काव्य की रचना। सहस्र नाम ने विष्णवे नमः हजारों नाम वाले विष्णु को नमस्कार है। तो नाम ने धनुषे बाणम क्रीड़ातु धनुष के लिए बाण को खरीद लो। स्थूल वपु से मोटी शरीर वाले के लिए मेदो युक्त भोजन मत दो। वैदुष्यम शौर्यम च उभाभ्याम यशोभ्याम भवता अभिनंदनम विद्वत्ता और वीरता दोनों के लिए आपका यश जो है उस यश के लिए हम अभिनंदन करते हैं।
हजारों नाम वाले शिव और विष्णु दोनों के लिए नमस्कार। धनुर्भ्याम बाणो क्रीड़ातु, दो धनुषों के लिए दो बाण खरीदो। स्थूल वपुर्भ्याम मेदो युक्तम भोजनम नद्या, यानी वसा युक्त भोजन मत। गुणाः यशोभ्य भवन्ति, गुण यश उत्पन्न करने के लिए ही होते हैं, गुणों से वो यश होता है। सहस्र नामभ्य देवेभ्य नमः, 1000 नामों वाले देवताओं को नमस्कार। धनुर्भ्य, बहुत से धनुषों के लिए। बाणान क्रीड़ातु, बहुत से बाण खरीद लो या आप खरीद लें। स्थूल वपुर्भ्य मेदो युक्तम भोजनम न ददातु, जो मोटी शरीर वाले हैं उनको चिकनाई युक्त भोजन मत दें। अनंत सप्ताह नाम यशसः, यानी यश से जाति का जन्म होता है। विष्णु सहस्त्र नाम से भक्ति निकलती है। धनुष से बाण निकलता है। स्थूल वपुष से स्वेद यानी पसीना निकलता है। तो द्विवचन में भी वही प्रयोग है, बहुवचन में भी वही प्रयोग है। मोटी शरीर वालों के लिए या से श्रांति उद्भवती, यानी थकान पैदा होती, श्रांति। धनुर्भ्य बाणा निस्रंति, धनुषों से बाण निकलते हैं। और विष्णु सहस्त्र नाम वाले यानी विष्णु के हजारों नामों से भक्ति उत्पन्न होती है। यशोभ्य ख्याति उद्भवती, और यशों से ख्याति उत्पन्न होती है। तो पंचमी विभक्ति यशोभ्य बहुवचनम। अजंत पुल्लिंग शब्दानाम षष्ठी विभक्ति। पश्यतु कथम भवति, राम शब्द से तू सर्वे जानते। राम से रामयो हो, रामाराम, राम का राम, दो रामों का, बहुत से रामों का। एक कवि का, बहुत दो कवियों का, बहुत से कवियों का। कवि नाम कालिदास श्रेष्ठ। भानो हो, सूर्य का प्रकाश, भानो हो प्रकाश, सर्वत्र प्रसरत इत्यादि। पित्रो हो, यानी दो लोगों का, माता पिता दोनों का। पित्रो हो, सेवाम कुर्वन्ति, षष्ठी विभक्ति। पितु आज्ञाम शिरो धार्यम करोतु। अजंत पुल्लिंग शब्दानाम सप्तमी। अत्र पश्यतु किं भवति, रामे, राम में अस्माकं विश्वासः अस्ति। रामयो हो, दो रामों में अस्माकं श्रद्धा अस्ति। रामेषु, बहुत से रामों में अस्माकं भक्ति अस्ति। तो कवौ, कवि में, कविषु कालिदास श्रेष्ठ। निर्धारण में यतश्च निर्धारणे षष्ठी और सप्तमी दोनों होती। भानौ तेजः भवति। पितृषु अस्माकं श्रद्धा भवति। जगत हृदय अत्र किं लिखितमस्ति, एतेषां शब्दानां वाक्यप्रयोगं करोतु। हलन्त नपुंसक लिङ् शब्दाः। जगत् जगति जगन्ति। हृद हृदौ हृदः, कर्म कर्मणि कर्माणि, धाम धामनि धामानि, सद्म सद्मनि सद्मानि, हवि हवसि हविंसि, धनु धनुषि धनुषि, आयु आयुषि आयुंसि, पयः पयसि पयांसि, चक्षु चक्षुषि चक्षुंसि, मनः मनसि मनांसि, यशः यशसि यशांसि। रूपम चलति वाक्यम। पूर्ण प्रत्यांत, पूर्ण प्रत्यांत अर्थात संख्या सहितम। प्रथम अस्ति, द्वितीय अस्ति, तृतीय अस्ति एवं। प्रथमः पाठः, दशमः पाठः, चतुर्थः पाठः, तृतीयः पाठः इत्यादि। तृतीयः बालकः क्रीडति, कन्दुकेन क्रीडति। चित्रे पश्यतु किं किं करोति, तथा लिखितमस्ति। षष्ठः बालकः रोदिति, षष्ठः बालकः रोदिति। किं कार्यमस्ति दृष्ट्वा वक्तव्यमस्ति। प्रथमः द्वितीयः तृतीयः चतुर्थः पंचमः षष्ठः सप्तमः अष्टमः नवमः दशमः। अत्र उत्तरम् अस्ति। चतुर्थः बालकः गायति, पंचमः तु नृत्यति, नवमः बालकः पठति, नवमः बालकः खादति, दशमः गच्छति, अष्टमः पिबति इत्यादि अस्ति। सम्यक् रूपेण दृश्यते। एवं पूर्ण प्रत्ययाः भवन्ति। पूर्ण प्रत्यय किं कुर्वन्ति, एकं द्वे त्रीणि सामान्य गणना गिनती अस्ति, परन्तु
पहला दूसरा तीसरा चौथा इत्यादि पूर्ण प्रत्यय कारणात् भवति प्रथमः द्वितीयः तृतीयः स्त्रीलिंगे आ मात्रा वर्धते प्रथमा द्वितीया तृतीया चतुर्थी इत्यादि तो षष्ठी बालिका षष्ठी तिथि कुछ लोग षष्ठमः षष्ठमी इत्यादि वदन्ति तो अशुद्धं भवति षष्ठः षष्ठी षष्ठम षष्ठम पाठम पठतु षष्ठी बालिका पिबति षष्ठः पाठः षष्ठः षष्ठः तो एवं सप्तम आधारेण मकारः न आगच्छति अत्र किमस्ति नपुंसकलिङ्गे अत्र मम श्रूयते प्रथमं द्वितीयं तृतीयं इत्यादि इत्यादि दशमं मन्दिरम् अष्टमं दाम आठवीं रस्सी दाम दामनी दामानी दाम दामन शब्द नपुंसकलिंग नकारान्त उपनेत्रम चश्मा अत्र किं अस्ति ज्ञानं प्रथमः पुल्लिङ्गे भवति प्रथमा नपुंसकलिङ्गे प्रथमम् इत्यादि अत्र एकादशः द्वादश इत्यादि अस्ति तो सर्वं गच्छति किन्तु अस्माकं पार्श्वे समयः न्यूनः भवति भवान् स्वमनसा गृहे अभ्यासं करोतु उद्यमेन हि सिद्ध्यन्ति वदतु का वदति पठतु सुवर्णा अम्बराम महोदय वदतु जितेन्द्र उद्यमे सिद्ध्यन्ति कार्याणि मनोरथे न हि सुप्तस्य सिंहस्य अभिसन्ति मृगाः सर्वाणि कार्याणि उद्यमेन एव सिद्ध्यन्ति न तु केवलं मनोरथैः येन प्रकारेण सुप्तस्य सिंहस्य मुखे मृगाः स्वयमेव न प्रविशन्ति प्रयत्नः करणीयः भवन्ति प्रयत्नः सर्वैः करणीयः प्रयत्न तो जीवने सर्वैः करणीयः सर्वदा करणीयः चरित्रस्य रक्षणं कथं कुर्मः महाभारते श्लोकः आगच्छति वृत्तं यन्त्रेण संरक्षेद वित्तवेत्ति च याति च अक्षीणो वित्ततः क्षीणो वृत्तस्तु हतोत हतः क्षीणो जो लिखा है दीर्घ इकार होना चाहिए यहाँ हरस और गलत छपा है और वैसे दूसरी बार क्षीणो लिखा उसी तरह का होना चाहिए वृत्तम यतनेन संरक्षेत द को हलंत होना चाहिए नहीं दिया है वृत्तम यतनेन संरक्षेत वृत्तम एति यानी आता है वृत्तम यानी धनम एति आता है च याति च और जाता है याति अर्थात जाता है गच्छति या धातु गमने ईड़ धातु गमने तो एति वृत्तम यतनेन संरक्षेत वृत्तम एति च याति च अक्षीणो वित्ततः क्षीणो धन से जो क्षीण हुआ व्यक्ति वह मानो अक्षीण है कुछ उसका गया नहीं वृत्ततस्तु हतो हतः और वृत्त यानी चरित्रम चरित्र से जो नीचे गिर गया वो मानो मर गया तो एवं कथा अस्ति स्वयमेव पठन्तु पुनः शीघ्रं समापनं कुर्मः वदतु